ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिराधाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्टो वसवः क्षिता इति यथर्त्वेवाग्नेरर्चिर्वर्णविशेषाः नीलार्चिश्च पीतका आर्चिश्चेते अथवा योरेकादश पुरुषस्येकादश स्त्रीकस्य प्रभ्राजमाना व्यवदाताः याश्च वासिकवैद्युताः रजताः परुषाः श्यामाः कपिला अतिलोहिताः ऊर्ध्वा वपतन्ताश्च वैद्युतैत्येकादश नैनं वैद्युतो हिनस्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राड् अङ्गारिर्बम्भारिः अस्तस्वस्तः कृशानुर्विश्वावसो मूर्धन्वांसो और्यवर्चाः कृतरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मिश्च देवागरगिरः नैनङ्गरो हिनस्ति य एवं वेद गौरीमिमायसि लीलानतक्षते एकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवुषे सहस्राक्षरा परमे व्योमन्यते वाचो विशेषणम् अथ निगदौ व्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्यन्मः सोधोपयः श्वापयो ग्रहमेधा आश्चेत्येते ये चेमेषमि विद्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति वृष्टिभिरते एव विभक्तिर्विपरीताः सप्तभिर्वातेरुदीरिताः अमोल्लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चेत्य वचाभिः भूमिं पर्जन्या जिन्वन्ते दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावता शिवानः प्रदिशो दिशः तच्छंयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं भेषजं शन्नोऽस्तु द्विपदे शञ्चतुष्पदे सोमपा असोमपा इति निगदौ व्याख्याताः व्यवदाताः हन्तिगरगिरस्तपसौदकं तृप्ता षष्ठदशपद एकञ्च सहस्रवृदयं भूमिः परं व्योम सहस्रवृत् अश्विना भुज्यो न सत्य विश्वस्य जगतस्पति जाया भूमिः पतिव्योम मिथुनन्तातुर्यथुः पुत्रो बृहस्पति रुद्रः सुरमा इति स्त्रीपुमम् शुक्रं वा मन्यद्यतं वा मन्यत विश्वरूपेऽनीद्योरिवस्थः विश्वाहिमाया अवथस्वधावन्तौ भद्रा वा आं पोषणा विहरातिरस्तु वासा आद्यौ चित्रो जगतो निधानो द्यावा भूमि चतुर्दशकं सखायो तावश्विना रासभा आश्वाहवं मे शुभस्पति आगतकं सूर्यया सह तिग्रह भुज्युवश्विनोदमेघे रयिन्नकश्चिममृवा अवाहाः तमोहथरुणोभिरा आत्मन्वतिभिः अन्तरिक्षत्पुद्भिरपोदकाभिः तिस्रः क्षपस्तिरः चिव्रजद्भिः नासत्या भुज्युमोहतुः पतङ्गैः समुद्रस्य धन्वन्नार्दस्य पारे त्रिभिरतैः शतपद्भिः षडश्वैः सवितारं विदन्वन्तम् अनुबध्नाति शाम्बरः आपपोशम्बरश्चैव सवितारे पशोऽभवत् त्यकुं सतृप्तं विदत्वेव भो सोमगिरं वशे अन्वेति दुर्ग्रवक्रियान्तम् आयसो यान् सोमतृप्सुषु सङ्ग्रामस्तमोऽद्योत्योतः वाचो गाह्विपाति तत् सदर्गोभिस्तवा आत्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतोस्थो अश्विनो ते एतेद्यः अश्विना ते एतेद्यः पृथिव्योः अहरहर्गर्भं दधाते तयोरेतो वत्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतो वत्सौ अग्निश्चादित्यश्च रात्रे वत्सः श्वेत आदित्यः अन्नोऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतो वत्सौ वृत्रश्च वैद्युतश्च अग्ने वृत्रः वैद्युतादित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतो वत्सौ उष्मा च नेहारश्च वृत्रस्योष्म वैद्युतस्य नेहारः तोतावेव प्रतिपद्येते सेयगुं रात्रे गर्भिणे पुत्रेण संवसते तस्या वा एतदुल्बणम् यद्रात्रौ रश्मयः यथागोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् प्रजयुष्णप्रजया च पशुभिश्च भवति एतमुद्यन्तमपि यन्तं चेति आदित्यः पुण्यस्य वत्सा अथ पवित्राङ्गिरसः
स्थोपोदकाभिर्वशे ददाते अग्निस्तयोरेतो वत्सो भवति चत्वारि च पवित्रवन्तः परिवाजमासते विदेशां रत्नोऽभिरक्षति व्रतं महस्समुद्रं वरुणस्थिरो दधे धीरा इच्छे कुर्दरणेश्वारभं पवित्रवन्ते पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषु विश्वतः अतप्ततनोर्न तदामो अश्नुते श्रिता सैद्वहन् तत्समाशत ब्रह्मादेवानाम् असतस्तद्ये तदक्षुः ऋषयः सप्तात्रिश्चेत् सर्वे त्रयो अगस्तिश्च नक्षत्रेशङ्कृतो वसन् अथ सवितुष्यावाश्वस्या वृत्तिकामस्य अमीयरक्षाणि तास उच्च नक्तन्ददृशे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकषच्चन्द्रमा नक्षत्रमेति तत्सवितुर्वृणेमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तरम्भगस्य धीमहि अपागोहत सविता त्रिभेण सर्वान् दिवो अन्धसः नक्तन्तान्यभवन्दृशे अस्तिस्ना सम्भविष्यामः नाम नामैव नाम मे नपुंसकं पुमागस्तस्मे स्थावरोऽस्मदजङ्गमः यजे यक्षयष्टाहे च मया भूतान्यक्षता वशवो मम भूतानि अनोबन्ध्योऽस्म्यहं विभो श्रियः सतेः ता उमे पुंसा आहुः पश्य दक्षन्वान्न विचेतदन्धः कविर्यः पुत्रस्य माचिकेत यस्ता विजाना स विदुः पिता सुत अन्धोमणमविन्दत तमनङ्गुलिरावेत् अग्रेवः प्रत्यमुञ्चत तमजह्वासष्टत ऊर्ध्वमूलमवक्षाकं रक्षण्यो वेद समृद्धि न स जनश्रद्दद्यात् मृत्युर्मामारयादितिः हसितगुं मृदितङ्गीतं वीणापनवलासितं व्रतं जीवं च यत्किञ्चित् अङ्गान्यस्तेव विद्धतत अतृश्यध्यायित अस्माज्जाता मे मिथोचरन् पुत्रो निर्वृत्या वै देहः अचेतायश्च चेतनः सतं मनमविन्दत सोऽनङ्गुलिरावयत् सोऽग्रीवः प्रत्यमुञ्चत सोजह्वोऽसष्टत नेतमृषं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् निधौ चरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आत्मग्नेरसन्दिष्टा एक अश्वमेकयोजनम् एकचक्रमेकधुरं वातधराजगतिं विभो रिष्यति न व्यधते नास्याक्षो यात सज्जते यच्छ्वेतान् रोहितागुश्चाग्नेः रथे युक्त्वादितिष्ठते एकया च दशभिश्च स्वभूते द्वाभ्यामिष्टये विगुंशत्या च तिसृभिश्च वासे त्रिगुंशता च नियद्भिर्वायवेता विमुञ्च ततक्षध्ये मे नाम मे चिकेत गीतं मृत्यमञ्च दुदते सप्त च आदनुष्व प्रतनुष्व उद्धमाधमसन्धम आदित्य चन्द्रवर्णानां गर्भमादेयः पुमान इतस्तिक्तगुं सूर्यगतं चन्द्रमसे संगृधे वारादञ्जनयाग्रेग्निं एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्देरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्नपाशिनः दधन्वेवताइः मामन्द्रेरिन्दहरिभिः याहि मयूररोमभिः मामा केचिन्निये मुरिन्नपाशिनः निधन्वेवताइमि अनभिष्टमहद्भिश्च निगृष्वे समायितैः काले हृत्वमापन्नैः इन्द्रायाय सहस्रक अग्निर्विभ्राष्टवसनः वायुष्वे च सकदृकः संवत्सरो विशोवर्णैः नित्यास्तेन चरास्तव सुब्रह्मण्योगं सुब्रह्मण्याम् इन्द्रागच्छरिवागच्छ मेधातिथेः मेषशनश्वस्य मेने गौरावस्कन्दिनाल्याये जारः कौशिकब्राह्मण गौतमब्रुवाण अरुणाश्वा इहागताः वसवः पृथिवीक्षितः अष्टो दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः दण्डस्थाखादर्दतः इतो रुद्राः पराङ्गताः उक्तगस्थानं प्रमाणं च पुरयित बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रथेनोदकवर्त्मना अप्सुषा च तद्वयोः उक्तो वेषो वासागुंसि च कालावयवानामितः प्रतीज्य वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रोहिणो मीमागुंसाञ्चक्रे तस्येषा भवति वाश्येव विद्युदते ब्रह्मण उदरनमसे ब्रह्मण उदीरनमसे ब्रह्मण आस्तरनमसे ब्रह्मण उपस्तरनमसे दृश्यते च मेने पराङ्गताश्चक्रे षट् च अपक्रामदगर्भिण्यः अष्टयोनेमष्टपुत्राम् अष्टपत्नीमिमां महे अहं वेदन मे मृत्युः न च मृत्युरगारत् अष्टयोऽन्यष्टपुत्रम् अष्टपतितमन्तरिक्षम् अहं वेदन मे मृत्युः न च मृत्युरगारत् अष्टयोनेमष्टपुत्राम् अष्टपत्नी ममोन्दिवम् अहं वेदन मे मृत्युः न च मृत्युरगारत् सुत्रामाणं महे मोषो अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवादितेः
विश्वे देवा अदितिः पञ्चजनाः विश्वे देवादितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासोदितेः ये जातास्तन्वः परे देवा उपप्रे सप्तभिः परामार्ताण्डमाश्रित सप्तभिः पुत्रैरदितेः उपप्रेत् पूर्वैयुगं प्रजाय मृतवेदत परामार्ताण्डमा भरदिते तानक्रमिष्यामः मित्रश्च धाता च आर्यमा च आगुंश्च भगश्च इन्द्रश्च विवस्वागश्चेत्येते हिरण्यगर्भो हगुंसश्रुतिशत् ब्रह्मजज्ञानं तदिप्रदमिते गर्भप्राजापत्यः अध पुरुषः सप्तपुरुषः अमोन्दिवगं सप्तभिरेते चत्वारि च अपक्रामदगर्भिण्यः यथा स्थानं गर्भिण्यः योऽसौ तपन्नुदेते